नमः ओम श्री सर्वसंघोरण्ये नमः ओम श्री सर्वविद्याविन्ये नमः शंकर्ये नमः सर्ववशन्ये नमः सर्ववसुधारण्ये नमः सर्ववसद्दाये नमः सर्वमहांकुशाये नमः सर्वकेचर्ये नमः योगिन्ये नमः कामाकर्षण्ये नमः आकर्षण्ये नमः स्पर्शाकर्षण्ये नमः रूपाकर्षण्ये नमः गन्धाकर्षण्ये नमः रसाकर्षण्ये नमः स्तुत्याकर्षण्ये नमः नामाकर्षण्ये नमः लीलाकर्षण्ये नमः आत्माकर्षण्ये नमः अमृताकर्षण्ये नमः ओम ऐं श्रीं सर्वासमरगोरगचक्रस्वामिन्ये नमः ओम ऐं श्रीं योगिन्ये नमः ओम ऐं श्रीं अमङ्गकुसुमाजे नमः ओम ऐं श्रीं अमङ्गमेकलाजे नमः ओम ऐं श्रीं अमङ्गमदनाजे नमः ओम ऐं श्रीं अमङ्गमेकलाजे नमः ओम ऐं श्रीं अमङ्गमदनाजे नमः ओम ऐं श्रीं अमङ्गरेकाजे नमः ओम ऐं श्रीं अमङ्गवेगन्ये नमः ओम ऐं श्रीं अमङ्गाङ्कुशाजे नमः ओम ऐं श्रीं अमङ्गमालिन्ये नमः ओम ऐं श्रीं सर्वसंक्षोभनचक्रस्वामिन्ये नमः ओम ऐं श्रीं उत्तरयोगिन्ये नमः ओम ऐं श्रीं सर्वसंक्षोभिन्ये नमः ओम ऐं श्रीं सर्वविद्याविन्ये नमः ओम ऐं श्रीं सर्वाकर्षण्ये नमः ओम ऐं श्रीं सर्वाह्लादन्ये नमः ओम ऐं श्रीं सर्वसम्मोहिन्ये नमः ओम ऐं श्रीं सर्वस्तम्भिन्ये नमः ओम ऐं श्रीं सर्वधर्मिन्ये नमः ओम ऐं श्रीं